बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। गुरुदेव भगवान की जय। श्री सुखदेव जी महाराज की जय। श्री व्यास जी महाराज की जय। श्रीमद्भागवते चतुर्थ स्कंधे अथ द्वाविंशो अध्याय। श्री राधा कृष्णाभ्यां नमः। श्री मैत्रेय उवाच। जनेषु प्रगृणत्स्वेवं प्रथुलविक्रमं तत्रोपजगमुर्मुनयश्चत्वारः सूर्यवर्चसः तांस्तु सिद्धेश्वरान् राजा व्योम्नोऽवतरोर्चसा लोकान् पापान् कुर्वत्या सानुगोचष्टलक्षितान् तद्दर्शनोद्गतान् प्राणान् प्रत्यादित्सुरिवोत्थितः ससदस्यानुगो वैन्य इन्द्रियोऽसो गुणानिव गौरवाद्यन्त्रितः सभ्यः प्रश्रयान्तकन्धरः विधिवत् पूजयाञ्चक्रे गृहीतार्घ्यहणासनान् तत्पादशौचसलिलैर्मार्जितालकबन्धनः तत्र शीलवतां व्रतम् आचरन् मानयन्निव हाटकासन् आसीनान् स्वधिष्णयेष्योपावकान् श्रद्धासंयमसंयुक्तः प्रीतः प्राह भवाग्रजान्। श्री प्रथुरवाच। अहो आचारितं किं मे मङ्गलं मङ्गलायनाः यस्य वो दर्शनं हासीत् दुर्दशानां च योगिभिः किं तस्य दुर्लभतरमिह लोके परत्र च यस्य विप्राः प्रसीदन्ति शिवो विष्णुश्च सानुगाः नैव लक्ष्यते लोको लोकान् पर्यटतोऽपि यान् यथा सर्वदसंसर्व आत्मानं येष हेतवः अधना अपि ते धन्याः साधवो ग्रहमेधिनः यद्ग्रहा ह्यर्हवर्याम्बुर्तृणभूमीश्वरावराः व्याललयद्रुमा वै तेऽप्यरिक्ताखिलसम्पदः यद्गृहीस्तास्तीर्थपादतीर्थविवर्जिताः स्वागतं वो द्विजश्रेष्ठा यद्व्रतानि मुमुक्षुवः चरन्ति श्रद्धया धीरा बाला एव बृहन्ति च कच्चिन्नः कुशलं नाथा इन्द्रियार्थार्थवेदिनां व्यवसनावाप एतस्मिन् पतितानां स्वकर्मभिः भवत्सु कुशलप्रश्न आत्मा रामे सुनेष्यते कुशला कुशला यत्र न सन्ति मतिवृत्तयः तदहं कृतविश्रम्भः सुहृदो वस्तपस्विनां सम्प्रच्छे भव एतस्मिन् क्षेमः केनाञ्जसा भवेत् व्यक्तमात्मवतामात्मा भगवानात्मभावनः स्वामनुग्रहाय मां सिद्धरूपी चरत्वजः। श्री मैत्रेय उवाच। प्रथोस्तत्सूक्तमाकर्ण्य सारं सुष्ठुमितं मधु स्वयमान इव प्रीत्या कुमारः प्रत्युवाचः। सनत्कुमार उवाच। साधु पृष्टं महाराज सर्वभूतहितात्मना भवता विदुषा चापि साधूनां मतिरीदृशी संगमः खलु साधूनां उभयेषां च सम्मतः यत् सम्भाषण सम्प्रश्नः
सर्वेषां वितनोतिशम् अस्तेव राजन् भवतो मधुद्विषः पादारविन्दस्य गुणानुवादने रतिर्दुरापा विधुनोति नैष्ठिकी कामं कषायं मलमन्तरात्मनः शास्त्रे स्वीयानेव सुनिश्चितो नृणां क्षेमस्य विमृशेषु हेतुः असंग आत्मव्यतिरिक्त आत्मनि दृढारतिर्ब्रह्मणि निर्गुणे च या शास्त्रधया भगवद्धर्मचर्यया जिज्ञासया आध्यात्मिकयोगनिष्ठया योगेश्वरोपासनया च नित्यं पुण्यश्रवः कथया पुण्यया च अर्थेन्द्रियारामसगोष्ठये तृष्णया तत्सम्मतानां परिग्रहेण च विवेक्तरुच्या परितोष आत्मन् विना हरेर्गुणपीयूषपानात् अहिंसया पारमहंसचर्यया स्मृत्या मुकुन्दाचरिताग्रसीधुना यमैरकामैर्नियमैश्चाप्यनिन्दया निरीहया द्वन्द्वतितिक्षया च हरेर्मुहुस्तत्परिकर्णपूर्गुणाभिधानेन विजृम्भमाणया भक्त्या ह्यसङ्गाः सदसत्यनात्मनि स्यान्निर्गुणे ब्रह्मणि चाञ्जसारथिः यदा रतिर्ब्रह्मणि नैष्ठिकी पुमान् आचार्यवान् ज्ञानविरागरंहसा दहत्य वीर्यं हृदयं जीवकोशं पञ्चात्मकं योनिमिवोत्थितोऽग्निः दग्धाशयो मुक्तसमस्तद्गुणो नैवात्मनो बहिरन्तर्विचष्टे परमात्मनोर्यद्व्यवधानं पुरस्तात् स्वप्ने यथा पुरुषस्तद्विनाशे आत्मानम् इन्द्रियार्थं च परं यदुभयोरपि सत्साशय उपाधौ वै पुमान् पश्यति नान्यदा निमित्ते सति सर्वत्र जलादावपि पुरुषः आत्मनश्च परस्यापि भेदां पश्यति नान्यदा इन्द्रियैर्विषयाकृष्टैराक्षिप्तं ध्यायतं मनः चेतनां हरते बुद्धे स्तम्भस्तोयमिव हृदात् भ्रश्यति अनुस्मृतिश्चित्तं ज्ञानभ्रंशः स्मृतिक्षये तद्रोधं कवयः प्राहुर् आत्मापहनवमात्मनः नातः परतरो लोके पुंसः स्वार्थव्यतिक्रमः यदध्यन्यस्य प्रेयस्त्वम् आत्मनः स्वव्यतिक्रमात् अर्थेन्द्रियार्थाभिध्यानं सर्वार्थापहनवो नृणां भ्रंशितो ज्ञानविज्ञान अद्येनाविशति मुख्यतां न कुर्यात् कर्हिचित् सङ्गं तमस्ति भ्रमतिरिषुः धर्मार्थकाममोक्षाणां यदत्यन्तविघातकं तत्रापि मोक्ष एवार्थ आत्यन्तिकतयस्यते त्रैवर्ग्योऽर्थो यतो नित्यं कृतान्तभयसंयुतः परे वरे चाये भावा गुणव्यतिकरादनु न तेषां विद्यते क्षेमम् ईश विध्वंसिताशिषां तत्त्वं नरेन्द्र जगतामथ तत्तस्थुषां च देहेन्द्रियासुधिषणात्म अभिरावृतानां यः क्षेत्रवित्तपयतया हृदि विश्वगाभिः प्रत्यक्षकास्ति भगवांस्त तं वेहि सोऽस्मि
यस्मिन्निदं सदसदात्मतया विभाति माया विवेक विधुति सृजिबाहि बुद्धिः तं नित्यमुक्त परिशुद्ध विबुद्ध तत्त्वं प्रत्यूढ कर्म कलिल प्रकृतिं प्रपद्ये यत् पाद पंकज पलास विलास भक्त्या कर्माशयं ग्रथितमुद्ग्रथयन्ति सन्तः तद्वन्न रिक्तमतयो यतयोऽपि रुद्ध स्रोतो गणास्तमरणं भज वासुदेवं कृच्छो महानिः भवार्णवमप्लवेशां षड्वर्गं क्रमसुखेन तितीर्षन्ति ततः त्वं हरेर्भगवतो भजनीयमङ्घ्रि कृतोडुपं व्यसनमुत्तरदुस्तराणम्। श्री मैत्रेय उवाच स एवं ब्रह्मपुत्रेण कुमारेणात्ममेधसा दर्शितात्मगतिः सम्यक् प्रशस्योवाच तं नृपः। श्री राजोवाच कृतो मेऽनुग्रहः पूर्वं हरिणार्तकम्पिना तमापादयितुं ब्रह्मन् भगवन् यूयमागता निष्पादितश्च कार्त्स्येन भगवद्घृणालुभिः साधुच्छिष्टं हि मे सर्वमात्मना सह किं ददे प्राणादाराः सुता ब्रह्मन् ग्राहाश्च सपरिच्छदाः राज्यं बलं महीकोश इति सर्वं निवेदितं सेनापत्यं च राज्यं च दण्डनेतृत्वमेव च सर्वलोकाधिपत्यं च वेदशास्त्रविदर्हति स्वमेव ब्राह्मणो भुङ्क्ते स्वं वस्ते स्वं ददाति च तस्यैवानुग्रहेणान्नं भुञ्जते क्षत्रियादयः यैरीदृशी भगवतो गतिरात्मवादे एकान्ततो निगमेभिः प्रतिपादितः नः तुष्यन्त्वदभ्रकरुणाः स्वकृतेन नित्यं को नाम तत्प्रतिकरोति विनोदपात्रम्। श्री मैत्रेय उवाच ता आत्मयोगपतये आदिराजेन पूजिताः शीलं तदीयं संसन्तः खे भुवन्मिश्रितां नृणां वैन्यस्तु धुर्यो महतां संस्थित्याध्यात्मशिक्षया आप्तकाममिवात्मानं मेन आत्मन्यवस्थितः कर्माणि च यथा कालं यथा देशं यथा बलं यथोचितं यथा वित्तं करोद ब्रह्मशात्कृतं फलं ब्रह्मणि विन्यस्य निर्विसङ्गः समाहितः कर्माध्यक्षं च मन्वान् आत्मानं प्रकृतेः परं ग्रहेषु वर्तमानोऽपि ससाम्राज्यश्रियान्वितः नासज्जतेन्द्रियार्थेषु निर्हम्मतिरर्कवत् एवमध्यात्मयोगेन कर्माण्यनुसमाचरन् पुत्रानुत्पादयामास पञ्चार्चिष्यात्मसम्मतान् विजिताश्वं धूम्रकेशं हयश्वं द्रविणं ब्रकं सर्वेषां लोकपालानां दधारैकः पृथुर्गुणान् गोपीथाय जगत्सृष्टेः काले स्वे स्वे अच्युतात्मकः मनोभागवृत्तिभिः सौम्यैर्गुणैः संरञ्जयन् प्रजाः राजेत्यधान्नामधेयं सोमराज इवापरः सूर्यवद्विसृजन् गृह्णन् प्रतपंश्च भुवो वसु
दुर्धर्षस्तेजसे वाग्निर्महेन्द्र इव दुर्जयः तितिक्षया धरित्रीव द्यौरिवाभीष्टदो नृणां वर्षति स्म यथा कामं पर्जन्य इव तर्पयन् समुद्र इव दुर्बोधः सत्त्वेनाचलराडिव धर्मराडिव शिक्षायाम् आश्चर्ये हिमवानिव कुबेर इव कोषाढ्यो गुप्तार्थो वरुणो यथा मातरिष्वेव सर्वात्मा बलेन सहसौ सजा अविसह्यतया देवो भगवान् भूतराडिव कंदर्प इव सौन्दर्ये मनस्वी मृगराडिव वात्सल्ये मनुवन्नृणां प्रभुत्वे भगवान् जः बृहस्पतिर्ब्रह्मवादे आत्मवत्त्वे स्वयं हरिः भक्त्या गो गुरुविप्रेषु विश्वक्सेनानुवर्तिषु ह्रिया प्रश्रयशीलाभ्याम् आत्मतुल्यः परोद्यमे कीर्त्योर्ध गीतया पुंभिस्त्रैलोक्ये तत्र तत्र हा प्रविष्टः कर्णरन्ध्रेषु स्त्रीणां रामः सतामिवः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थ स्कंधे पृथुचरिते द्वाविंशो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ त्रयोविंशो अध्यायः। श्री मैत्रेय उवाच दृष्ट्वात्मानं प्रवसमे कदा वैन्य आत्मवान् आत्मना वर्धिताशेष स्वानुसर्गः प्रजापतिः जगतस्तस्थुश्च चापि वृत्तिदो धर्मभृत्सतां जगतस्तस्थुश्चापि वृत्तिदो धर्मभृत्सतां निष्पादितेश्वरादेशो यदर्थमिह जज्ञिवान् आत्मजेष्वात्मजाम्यस्य विरहाद्रुदतीमेव प्रजासु विमनः स्वेकः सदा रोगात्तपोवनं तत्राप्यदाव्यनियमो वैखानसुसम्मते आरब्ध उग्रतपसि यथा स्वविजये पुरा कंदमूलफलाहारः शुष्कपर्णासनः क्वचित् अभक्षः कतिचित् पक्षान् वायुभक्षस्ततः परं ग्रीष्मे पञ्चतपावीरो वर्षाश्वासारषण्मुनिः आकण्ठमग्नः शिशिरे उदके स्थण्डिलेशयः तितिक्षुर्यतवाग्दान्त ऊर्ध्वरेताजितानिलः आरिराधैषुः कृष्णं अचरत्तप उत्तमम् तेन क्रमानुसिद्धेन ध्वस्तकर्मामलाशयः प्राणायामै सन्निरुद्ध षड्वर्गश्चिन्नबन्धनः सनत्कुमारो भगवान् यदाहाध्यात्मिकं परं योगं तेनैव पुरुषं भजत पुरुषर्षभः भगवद्धर्मिणः साधो श्रद्धया यततः सदा भक्तिर्भगवति ब्रह्मण्य अनन्यविषया भवत् तस्यान्नया भगवतः परिकर्म शुद्ध सत्त्वात्मनस्तदनु संस्मरानुपूर्त्या ज्ञानं विरक्तिमद भून्नसितेन येन चिच्छेद संशयपदं निजजीवकोशं छिन्नान्यधीरधिगतात्म गतिर्निरीह स्तत्यजे अच्छिन्नतिदं
व्युनेन येन तावन्न योगगतिभिर्यतिर्प्रमत्तो यावद्गदाग्रज कथासु रतिं न कुर्यात्। एवं सबीरप्रवरः संयोजात्मानमात्मनि ब्रह्मभूतो दृढं काले तत्याजस्वं कलेवरं सम्पीडय पायुं वायुमुत्सारयन् शनैः नाभ्यां कोष्ठेष्वस्थाप्य हृदुरः कण्ठशीर्षणि उत्सर्पयंस्तु तं मूर्ध्नि क्रमेणावेश्य निःस्पृहः वायौ छितौ कायं तेजस्तेजस्वयुयुजत् खान्याकाशे द्रवं तोये तथा स्थानं विभागशः क्षितिमम्भसि तत्तेजस्यदो वायौ नभस्यमुम् इन्द्रियेषु मनस्तानि तन्मात्रेषु यथोद्भवम् भूतादिनामुन्युत्कृष्य महत्यात्मनि सन्दधे तं सर्वगुणविन्यासं जीवे मायामये न्यधात् तं चानुशयमात्मस्थं सावनुशयी पुमान् ज्ञानवैराग्यवीर्येण स्वरूपस्थो जुहात् प्रभु अर्चिर्नां महाराज्ञी तत्पत्न्य अनुगता वनं सुकुमार्य तदर्हा च यत्पद्भ्यां स्पर्शनं भुवः। अतीव भर्तुर्व्रतधर्मनिष्ठया शुश्रूषया च रसदेहयात्रया नाविन्दतार्ति परिकर्षितापि सा प्रेयस्करस्पर्शनमाननिवृत्तिः देहं विपन्नाखिलचेतनादिकं प्रत्युः पृथिव्या दैत्यस्य चात्मनः आलक्ष्य किञ्चिच्च विलप्य सा सती चितामथारोपयददृशानुनि विधाय कृत्यं हृदनिजलाप्लुता दत्तोदकं भर्तुरुदारकर्मणः नत्वा दिविस्थांस्त्रिदशांस्त्रिपरित्ये विवेशवह्नि ध्यायति भर्तृपादौ विलोक्यानुगतां साध्वीं प्रथुम्बीरवरं पतिं तुष्टुभुर्वरदा देवपत्न्या सहस्रशः कुर्वत्यः कुसुमासारं तस्मिन् मन्दरसानुनि नदत्स्वमर्तूर्येषु गुणन्ति स्म परस्परं देव्यः ऊचु अहो इयं वधूर्धन्या या चैवं भूभुजां पतिं सर्वात्मना पतिं भेजे यज्ञेशं श्रीर्वधूरिव सैषा नूनं व्रजत्यूर्ध्वम् अनुवैन्यं पतिं सती पश्यतास्मान्तीत्यार्चित् उर्विर्भावेन कर्मणा तेषां दुरापं किं त्वन्यन् मर्त्यानां भगवत्पदं भुवि लोलायुषो ये वै नैष्कर्यं साधयन्त्युत सवञ्चितोऽवतात्मधृक् कृच्छ्रेण महता भुवि लब्ध्वापवर्ग्यं मानुष्यं विषयेषु विसज्जते। श्री मैत्रेय उवाच स्तुवते सुमरस्त्रीषु पतिलोकं गता वधू यं वा आत्मविदां धुर्यो वैन्यः प्रापाच्युताशयः इत्थं भूतानुभावोऽसौ प्रथुः सा भगवत्तमः कीर्तितं तस्य चरितम् उद्दां चरितस्य ते य इदं सुमहत्
पुण्यं श्रद्धया वहितः पठेत् श्रावयेत् शृणुयाद्वापि सा प्रथोः पदवीमियात्। ब्राह्मणो ब्रह्मवर्चस्वी राजन्यो जगति पतिः वैश्यः पठन् विट्पतिः स्यात् शूद्रः सत्तमतामियात्। त्रिकृत्व इदमाकर्णे नरो नार्यथवा द्रता अप्रजः सुप्रजतमो निर्धनो धनवत्तमः। अस्पष्टकीर्तिः सुयशा मूर्खो भवति पंडितः इदं स्वस्यैनं पुंसाम् अमङ्गल्यनिवारणं। धन्यं यशस्यमायुष्यं स्वर्गं कलिमलापहं धर्मार्थकाममोक्षाणां सम्यक् सिद्धमभीप्सुभिः। श्रद्धयैतदनुश्राव्यं चतुर्णां कारणं परं विजयाभिमुखो राजा श्रुत्वैतदभियाति यान् बलिं तस्मै हरन्त्यग्रे राजानः पृथिवे यथा मुक्तान्यसङ्गो भगवत्ये अमलां भक्तिमुद्वहन्। वैन्यस्य चरितं पुण्यं शृणुयात् श्रावयेत् पठेत् वैचित्र्यवीर्याभिहितं महन्मायात्म्यसूचकम्। अस्मिन् कृतमतिर्मर्त्यः पार्थिवीं गतिमाप्नुयात् अनुदिनमिदम् आदरेण शृण्वन् पृथुचरितं प्रथयन् विमुक्तसङ्गः भगवति भवसिन्धुपोतपादे सा च निपुणां लभते रतिं मनुष्यः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थे स्कन्धे त्रयोविंशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदं तुभ्यमेव समर्पितं। श्री सुखदेव जी महाराज की जय। श्री व्यास जी महाराज की जय। अपने गुरु माता पिता की जय। संत समाज की जय। जय जय श्री सीताराम। जय जय श्री राधे। हर हर महादेव। बोलो गुरुदेव भगवान की जय।